ओम मंगलम भगवान विष्णु मंगलम गरुड़ध्वज मंगलम पुंडरीकाक्ष मंगलायतनो हरि सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते आचम्याम ओम केशवाय नमः ओम नारायणाय नमः ओम माधवाय नमः हस्तौ प्रक्षालनं गोविंदाय नमो नमः ओम य पवित्रः पवित्रो वा सर्वावस्थांगदोऽपि वा यः स्मरेत् पुण्डरीकाक्षं स वा याभ्यन्तरः सुधि ओम पुण्डरीकाक्ष पुनादो पुण्डरीकाक्ष पुनादो पुनादु पुण्डरीकाक्षः स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टानेभिः स्वस्ति नो बृहस्पतिर्दधातो द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोघदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः साम शान्तिरेधि जतो यतः समीहसे ततो नो अभयं गुरु सन्नः गुरुप्रजाभ्यो भयं नः पशुभ्यः सुशान्तिर्भवतो श्रीमन्महागणाधिपतये नमः विश्वेशं माधवं दुण्डिं दण्डपाणिं च भैरवम् वंदे काशीं गुहां गंगां भवानी मणिकर्णिकां वक्रतुंड महाकाय सूर्यकोटिसमप्रभा निर्विघ्नं गुरुमे देवा सर्वकार्येषु सर्वदा विनायकं गुरुं भानुर्ब्रह्म विष्णुर्महेश्वरान् सरस्वती प्रणम्यादौ सर्वकामार्थसिद्धये धर्मकामार्थसिद्धये सिद्धिबुद्धिसहिताय स्वस्ति श्रीमन्महागणाधिपतये नमः सङ्कल्पः हस्ते जलाक्षतभुजपाणिं गृहीत्वा सङ्कल्पं स्मरेयुः ॐ तिथि विष्णुस्तथा वारं नक्षत्रं विष्णुरेव च योगस्याकरणं चैव सर्वं विष्णुमयं जगत ॐ विष्णुरविष्णुरविष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णुराज्ञः प्रवर्तमानस्याद्य श्रीब्राह्मणो निये द्वितीयप्रारथे श्रीस्वीतवाराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे युगे कलियुगे कलिप्रथमचरणे जम्बुद्वीपे भरतखण्डे भारतवर्षे आर्याव्रते कदीशान्तर्गते अविमुक्तवाराणसी क्षेत्रे आनन्दवने महाश्मशाने गौरीमुखे त्रिकण्टकविराजिते भागीरथ्याः उत्तरवाहिन्याः पश्चिमे दिग्भागे प्रभवादिषष्ठी संवत्सराणाम मध्ये पिङ्गलनामाब्दसंवत्सरे श्रीसूर्ये सोम्यायणीयाम्यगूलः वृषमऋतौ मासानां मासोत्तमे मासे महामाङ्गल्यप्रदमासे शुभे ज्येष्ठमासे शुक्ले पक्षे शुक्लपक्षीया अद्य द्वादश्यायां महापर्वण पुण्यतिथौ भौमवासराणवितायां शुभनक्षत्रे शुभयोगे शुभकरणे शुभचन्द्रे शुभसूर्ये शेषे शुग्रहेषु यथा यथा राशियस्थानैस्थितेषु तत्सु एवं ग्रहगुणगणविशेषणविशिष्टायां वेलायां शुभपुण्यतिथौ गोत्रनामः समस्तदेशवासिनां प्रतिनिधिभूतोऽहम् आत्मनः श्रुतिस्मृतिपुराणोक्त वेदोक्तशास्त्रोक्त पुण्यफल्यप्राप्त्यर्थम् शरीरे आरोग्यता प्राप्त्यर्थम् सर्वत्र यश विजय कीर्तिलाभादि प्राप्त्यर्थम् विशेषतः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मां कश्चित् दुःखभाग् भवेत् इति कामनयाः श्रीगङ्गादेवी सुप्रसन्नार्थं च अद्य बहुभिः ब्राह्मणैः सह मातेश्वरी गङ्गादेवी पूजनम् अहं करिष्ये तत्रादौ निर्विघ्नता सनसिद्ध्यर्थम् आदौ गणेशयम्बिकयोः स्मरणं च करिष्ये ॐ मा गणानन्द्वा गणपति गुंहवामहि प्रियाणन्द्वा
प्रियपदि गुंहवामहे निधीनान्द्वानिधिपदि गुंहवामहे वसो मम आहमदानि गर्भदम त्वमदासि गर्भदम अम्बे अम्बिकेम् बालिके नमानयति कश्चन स सस्यस्वगः सुभद्रिकाम् कम्बीलवासिनीम् ध्यायि ध्यानम् समर्पयामि श्रीगणेशाम्बिकाभ्याम् नमः मातेश्वरि गङ्गादेवी पूजनम् मदध्यानम् नमो देव्यै महादेव्यै शिवायै सततम् नमः नमः प्रकृत्यै भद्रायै निहता प्रणता स्मताम् ध्यायि ध्यानम् समर्पयामि मातेश्वरि गङ्गादेव्यै नमः एतानि पाद्यम् अर्घ्यम् मुखे आत्मनियम् सर्वाङ्गे स्नानीयम् जलम् समर्पयामि यथ पयस्नानम् ॐ पयः पृथिव्याम् पयवो खदेघुपय दिव्यन्तरिक्षे पयोधाः पयस्वदेः प्रदिशः सन्तु मह्यम् पयस्नानम् समर्पयामि मातेश्वरि गङ्गादिव्यै नमः पयस्नानाम् ते सुद्योदकस्नानम् ॐ देवस्य त्वासविदुः प्रसवे शृणोर् बाहुव्याम् पोषणो हस्ताभ्याम् शुद्ध्योदकस्नानीयम् जलम् समर्पयामि मातेश्वरि गङ्गादिव्यै नमः गन्धाक्षतपुष्पाणिम् ॐ गन्धद्वारम् दुराधर्षाम् नित्यपुष्टाम् गरेशणिम् ईश्वरीम् सर्वभूतानाम् दामिहो भव्वये श्रियाम् अक्षण्णमीमदन्तसवप्रिया अधूखदा स्तोखदस्वभाणवो विप्राणविष्ठयामदि जोजानविन्द्रदे हरे ओखदेः प्रतिमो दधवम् पुक्पवदेः प्रसुवरेः अथवा इव सजिद्वरेर्भेरुदा पारयिष्वः काण्डात् काण्डात् प्ररोहन्ति परुघः परुघस्परि एवाणो दुर्भे व्रदनु सहद्रेण सदेन च नमो विल्मिने जगवजिने च नमो पर्मिने च परुधिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च इदम् विस्तुर्विजग्रमेत्रे धाणि दधे पदम् समूढमस्य वाग्मु सुरेशवाः गन्धाक्षतपुष्पाणिम् दुर्वाङ्गुराण बिल्वपत्राणि वा तुलसीदलाणिम् समर्पयामि मातेश्वरि गङ्गादिव्यै नमः ॐ अहिरिव भोगैः व्रजेति बाहुञ्जाय हेतिम् परिबाधमाणः हस्तगणो विश्वाभयुणानि विद्वान् पुमान् पुमाग्गुसम् परिबाधु विश्वदः सिन्धोरिव प्राध्वणे सुधनासोपादप्रमियः पदयम् दिजिह्वाः दृतस्य धार अरुघोणपाजी काष्ठाभिन्दण्डोर्मिभिः पिण्वमाणः सौभाग्यद्रव्याणिम् सिन्दुराभूषणम् समर्पयामि मातेश्वरि गङ्गादिव्यै नमः नैवेद्यमाहुम् नाभ्या आसीदन्तरिक्षग्नो श्रीस्नोर्द्यौः समवर्तदाभ्याम् भो मृदिजा श्रोत्रार्दधा लोकाम् अकल्पयम् न निवेद्यम् निवेदयामि निवेद्याम् देवम् प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्याणाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ब्रह्मणे नमः मध्ये मध्ये पानीयमुत्तरा भोषणम् जलम् समर्पयामि हस्तौ प्रक्षालनम् आरारदिक्यम ज्वालामालिन्यै नमः ह्रीम् रत्नेश्वर्यै नमः शरभोपदारार्थे गन्धाक्षतपुष्पाणिम् समर्पयामि ॐमिदग्गुम् हविः प्रजननम् मे अस्तु दशवीरग्गुम् सर्वगणग्गुम् स्वस्तये आत्मसनि प्रजासनि पशुसनि लोकसन्न्यभयसनि अग्निः प्रजाम् बहुलम् मे करोत्वन्नम् पयोरेतु असमासु दत्त कर्पूरगौरम् करुणावतारम् संसारसारम् भुजगेन्द्रहारम् सदा वसन्तम् हृदयारविन्दे भवम् भवानी सहितम् नमामि कदलीकर्वशम्भूतम् कर्पूरम् सुप्रदीपिकाम् आरारदिग्यमहम् कुरु मे वस्य मे वरदा भव कर्पूरनिरान्दनम् समर्पयामि जलेनाशीतलीकरणम् पुष्पै देवताभिवन्दनम् आरोग्यार्थे आत्माभिवन्दनम् परमात्माभिवन्दनम् आरारदिग्रहणम् हस्तौ प्रक्षालनम् मन्त्रपुष्पाञ्जलिः ॐ यज्ञेन यज्ञमयजम् ददेवास्तानि सर्वाणि प्रथमान्यासम् न देहणागम् महिमाणः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः गङ्गातरङ्गरमणीयजडाकलापम् गौरी निरन्तरविभूषित वामभागम् नारायणप्रियमदङ्गमदापहारम् वाराणसीपुरपतिम् भज विश्वनाथम्
गंगा गंगेति यो ब्रूयात योजनानां सदैरपि मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति नानः सुगन्धिपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्तं गृहाण परमेश्वरे मन्त्रपुष्पाञ्जलिं समर्पयामि मातेश्वरि गङ्गादिव्यै नमः ॐ जे तीर्थानि प्रचरन्ति श्रीकास्तानि गङ्गिनः देहाग्मुसहद्रयो जणे वधन्वा निदन्मसि नमः सर्वितार्थाय जगदाधारहितवे साष्टाङ्गोऽयं प्रणम्यस्तु प्रयत्नेन मया कृता अन्यथा शरणं नास्ति त्वमेवा शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वरे हस्ते जलं गृहीत्वा अनेन कृतार्जनेन पूजनेन मातेश्वरि गङ्गादेवी पूजनप्रियतां नमः सत्याः सन्तु यजमानस्य कामाः बोलिये गंगा माता की जय नमः पार्वती पदये हर हर महादेव ध्यान दे गंगा सेवा निधि द्वारा संकल्प अभियान सभी भक्तों से निवेदन है जो जहां है वहीं पे दोनों हाथ जोड़ लें और मां गंगा के पावन तट पे यह मानसिक संकल्प लें कि मैं मां गंगा को भारतवर्ष को स्वच्छ व निर्मल रखूंगा एवं जल संरक्षण के भी प्रति हम सभी संकल्प लें। ओम अद्यात् प्रवचारितेवं ग्रह गुणगण विशेषण विशिष्टायां भेलायां शुभपुण्यतिथौ आद्यस्मिन् गंगा सेवानिधिस्तत्त्वावधाने गंगा महा आरती वेलायां वयं सर्वेशं भूया मातरं गंगां शुचिं निर्मलं जगरतो संकल्पं गृणीमः प्रतिज्ञां च कुर्मः ॐ तज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तथैवैति दूरङ्गमं ज्योतिघं ज्योतिरे कन्दं मे मणः शिव सङ्कल्पमस्तु सङ्कल्पसिद्धिरस्तु नमः पार्वतीपदये हर हर महादेव।